दशमस्कन्धः अथ षट्सप्ततितमोऽध्यायः 76th chapter रागम् अठाना श्रीशुक उवाच अथा अन्यदपि कृष्णस्य शृणु कर्माद्भुतं क्रीडा नरशरीरस्य यथासौ उपपतिर्हतः शिशुपान्तकशालो रुक्भाग आगतः यदुभिर्निश्चितः सङ्ख्ये जरासन्धारयस्तदा शाल्वप्रतिज्ञामकरोत् शृण्वदान् सर्वभूभुजा अयादवीक्ष्मां करिष्ये पौरुषं मम पश्यत इति प्रतिज्ञाय देवं पशुपतिं प्रभुम् आराधयामास नृपां सुमुष्टिं सकृत्प्रसन्न संवत्सरान्ते भगवान् आशुतोष उमापतिः परेण चन्दयामास शाल्वं शरणमागतं देवास्यानां गन्धर्वराक्षसाम् अभेद्यं कामगम्बं प्रेषयानं वृष्टिभीषणं ततेति गिरिशादिष्टो मयः परपुरञ्जयः पुरं निर्माय शाल्वाय प्रादासौपमयस्वयं कामगम्यानं तपो तमोधामधुरासतमो ययो द्वारवतीं शाल्वो वैरं वृष्टि कृतं स्मरन् निरुद्य सेनया शाल्वो महत्या वरदर्शभ पुरीं बभञ्जो पवनानि उद्यानानि च सर्वशः सकोपुराणि द्वाराणि प्रासादानतूलिकाः विकारांस विमानाग्र्याणि पेतुः शस्त्रवृष्टयः शिलाद्रुमाशासनयः सत्पासार शर्कराः प्रचण्डः चक्रवातो अभूतेरथचाच्छादिता दिशः इत्यद्य पृष्ठस्य गरीवृषो नाभ्यपद्यदशं राजन् त्रिपुरेण यथा बहिः प्रद्युम्नो भगवान् वीक्ष्य वाद्यमानानि च प्रजाः मामैष्टेति अभ्यदात् वीरो रथारूढो महायशाः सात्विकश्च उदेष्टश्च साम्बो क्रूरसहानुजः हार्दिक्यो भानुविद्धश्च गदश्च शुकसारणौ परे च महेश्वासा रथयूतपयूतपाः निर्ययुर्दंशिता गुप्ता रथे बाष्पपतादिभिः तदः शाल्वानां यदुभिः सह यथा सुराणां विबुधैः तुमुलं लोमहर्षणौ दाश्च सौभपतेर्माया दिव्यास्त्रैरुक्मिणी सुतः क्षणेन नाशयामास नैषं तम इवोष्णगुः पञ्चविंशत्या स्वर्णपुङ्कैः अहोमुखैः शाल्वस्य द्विजिनीपालं शरैः तपपर्वभिः शतेना ताडयच्छ शाल्वमेकेकेनास्य सैनिकान् दशनेत्रेण वाहनानि त्रिभिः तदद्भुतं महत्कर्म प्रद्युम्नस्य महात्मनः दृष्ट्वा तं पूजयामासु सर्वे स्वपरसैनिकाः बहुरूपैकरूपं तद् दृश्यते न च दृश्यते मायामयं मयकृतं दुर्विभाव्यं परैरभूत् क्वचित् भूमौ क्वचित् द्योम्नि गिरिमूर्ध्निजले क्वचित् अलातचक्रवद्भ्राम्यत् सौभं तत् दुरवस्थितौ यत्र यत्र उपलक्ष्येत सौभः सकसैनिकः शाल्वः ततस्ततो मुञ्चन् शरान् सात्पतयूतपाः शरैर्दीर्घसंस्पर्शैः आशीविषदुरासुदैः पीड्यमानपुराणिकः शाल्वो मुख्यत्परेरितैः शाल्वानीकपशस्त्रौगैः वृष्टिवीराभिषादिताः न दत्यजूरणं स्वं लोकद्वयजिगीषवः शाल्वामाद्योऽद्युमान् नाम प्रद्युम्न प्राक् प्रपीडितः आसाद्य गदया मौर्व्या व्याहत्य व्यनदद्बली प्रद्युम्नं गदया शीर्णवक्षस्थलमरिन्दमम् अपोवाहन्नात् सूतः धर्मविद्दारुकात्मजः लब्धसंज्ञो मुहूर्तेन कश्चित् सारथिमब्रवीत् अहो साद्विधं सूत यद्रणान्मे अपसत्पणम् नयदूनां कुले जातः श्रूयते रणविच्युतः विनामत्क्लीब चित्तेन सूतेन प्राप्त किल्बिषात् किं वक्ष्ये विसङ्गम्य पितरो रामकेशवो युद्धात् सम्यक् अपक्रान्तः पृष्टः तत्रात्मनक्षमं व्यक्तं मे कथयिष्यन्ति हसन्त्यो भ्रातृजामयः क्लैब्यं कथं वीरः तवान्यैः कथ्यतामृते सारथिरुवाच धर्मनिष्पन्न कृतमेतन्मया विभो सूतकृक्षकथं रक्ष्येत् दिनं सारथिं वृद्धि एतद्विदित्वा तु भवान् मया पोवाहितोरणात् उपसृष्टः परेण इति मूर्छितो गदया हतः इति श्रीमद्भागवते महापुराणे
पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे शाल्वयुद्धे षट्सप्ततितमोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनम्। गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।